ईशावास्योपनिषत्। पूर्णमिदं पूर्णमदः पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। पूर्णमिदं पूर्णमदः पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ईशावास्यमिदं सर्वं यत्किञ्च जगच्चां जगत् तेन त्यक्तेन भुञ्जीदाहमागृतः कस्य स्विद्धनम्। कुर्वन्नेवेह कर्माणि जिजीविषेत् शतकं समाः एवं त्वयि नान्यत्ते तोऽस्ति न कर्म लिप्यते नरे। असुर्यानामते लोकाः अन्धेन तमसावृताः तांस्ते प्रेच्छाभिगच्छन्ति एके चात्महनो जनाः। अनेजदेकं मनसो जवीयो वैनद्देव आप्नुवन् पूर्वमर्षत् तद्धावतो ज्ञानच्छेति तिष्ठत् तस्मिन्नपो मातरिश्वा ददाति। तदेजति तन्नैजति तद्दूरे तद्वदन्ति के तदन्तर्यस्य सर्वस्य तदु सर्वस्यास्य बाह्यतः। यस्तु सर्वाणि भूतानि आत्मनेवानुपश्यति सर्वभूतेषु चात्मानं ततो नाविजुगुप्सते। यस्मिन् सर्वाणि भूतानि आत्मैवाभूद्विजानतः तत्र को मोहकः शोकः एकत्वमनुपश्यतः। सपर्यगाचक्रमकायमव्रणम् अस्नाविरं शुद्धमपापविद्धम् कविर्मनीषी परिभोः स्वयंभूः यदा तज्जतोत्थान् वेददा शाश्वतीभ्यः समाभ्यः। अन्धं तमः प्रविशन्ति ये विद्यामुपासते ततो भूयायवते तमो यावो विद्यायामृताः। अन्यदेवाहुर्विज्जया अन्यदाहुरविज्जया इति शुश्रमधीराणां येन सद्धा चक्षिरे। विज्जां च यस्तद्वेदो भयघंसः अविद्ययामृच्छं ते त्वा विद्ययामृतमश्नुते। अन्धं तमः प्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमो यावो सुभूत्यामृताः। अन्यदेवाहुसम्भवात् अन्यदाहुरसम्भवात् इति शुश्रुमधीराणां येन स्तद्धा चक्षिरे। सम्भूतिं च विनाशं च यस्तद्वेदो भयघंसः विनाशेन मृच्छं ते त्वा सम्भूत्यामृतमश्नुते। हिरण्मयेन पात्रेण सज्जस्यापिहितं मुखं तत्त्वं पोषन्नपावृणु सज्जधर्माय दृष्टये। हिरण्मयेन पात्रेण सज्जस्यापिहितं मुखं तत्
त्वं पोषन्नपावृणु सच्चद्धर्माय दृष्टये ॐ पूषण्येकशेयमसूर्यप्राजापच्च व्योहरस्मिन् समूहतेजः यत्ते रूपं कल्याणतमं तत्ते पश्यामि योऽसावसौ पुरुषः सोऽहमस्मि ॐ वायोरनिलममृतम् अथेदं भस्मान्तं शरीरम् ॐ क्रतो स्मर कृतं स्मर क्रतो स्मर कृतं स्मर ॐ अग्नेन यसुपधाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोजस्मज्जुहुरानमेनः भूयिष्ठां ते नमवुक्तिं विधेम ॐ अग्नेन यसुपधाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोजस्मज्जुहुरानमेनः भूयिष्ठां ते नमवुक्तिं विधेम శాంతి మంత్రము ఓం పూర్ణమిదం పూర్ణమదః పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే